श्रीहनुमान् मङ्गलाष्टकं वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभाद्रप्रभूताय मङ्गळं श्रीहनुमते करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय मङ्गलं श्रीहनुमते सुवर्छलाकळत्राय चतुर्हुजधराय च उष्ठ्रारूढाय वीराय मङ्गलं श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्भरधराय च तप्तकाञ्चनवर्णाय मङ्गलं श्रीहनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय मङ्गलं श्रीहनुमते रम्भावनविहाराय गन्धमातनवासिने सर्वलोकैकनाथाय मङ्गलं श्रीहनुमते पञ्चाननाय भीमाय कालनिमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते केसरीपुत्रदिव्याय सीतान्वेषपराय च वानराणां वरिष्ठाय मङ्गळं श्रीहनुमते इति श्रीमान् हनुमान् मङ्गलाष्टकं सम्पूर्णम्